अथ 15 सर्गः। सवीक्षमाणस्तत्रस्थो मार्गमाणश्च मैथिलीम् अवेक्षमाणश्च महीम् सर्वाम् तामन्वैक्षत। सन्तानकलताभिश्च पादपैरुपशोभिता दिव्यगन्धरसोपेताम् सर्वतः समलङ्कृता ताम् सनन्दनसङ्काशाम् मृगपक्षिभिरावृता हर्म्यप्रासादसम्बाधाम् कोकिलाकुलनिस्वनाम् काञ्चनोत्पलपद्माभिर्वापीभिरुपशोभिता बह्वासनकुथोपेताम् बहुभूमिगृहायुताम् सर्वर्तुकुसुमैरम्यैः फलवद्भिश्च पादपैः पुष्पितानामशोकानाम् श्रिया सूर्योदयप्रभाम् प्रदीप्तामिव तत्रस्थो मारुतिः समुदैक्षत। निष्पत्रशाखाम् विहगैः क्रियमाणामिवासकृत् विनिष्पतद्भिः शतशश्चित्रैः पुष्पावतंसकैः समूलपुष्परचितैरशोकैः शोकनाशनैः पुष्पभारातिभारैश्च स्पृशद्भिरिव मेदिनीम् कर्णिकारैः कुसुमितैः किंशुकैश्च सुपुष्पितैः सदेशः प्रभया तेषाम् प्रदीप्त इव सर्वतः। पुन्नागाः सप्तपर्णाश्च चम्पकोद्दालकास्तथा विवृद्धमूला बहवः शोभन्ते स्म सुपुष्पिताः। शातकुम्भनिभाः केचित् केचिदग्निशिखप्रभाः नीलाञ्जननिभाः केचित् तत्राशोकाः सहस्रशः। नन्दनम् विबुधोद्यानम् चित्रम् चैत्ररथम् यथा अतिवृत्तमिवाचिन्त्यम् दिव्यम् रम्यश्रियायुतम् द्वितीयमिव चाकाशम् पुष्पज्योतिर्गणायुतम् पुष्परत्नशतैश्चित्रम् पञ्चमम् सागरम् यथा सर्वर्त्वपुष्पैर्निचितम् पादपैर्मधुगन्धिभिः नानानिदानैरुद्यानम् रम्यम् मृगगणद्विजैः अनेकगन्धप्रवहम् पुण्यगन्धम् मनोहरम् शैलेन्द्रमिव गन्धाढ्यम् द्वितीयम् गन्धमादनम् अशोकवनिकायाम् तु तस्याम् वानरपुङ्गवः सददर्शाविदूरस्थम् चैत्यप्रासादमूर्जितम् मध्ये स्तम्भसहस्रेण स्थितम् कैलासपाण्डुरम् प्रवालकृतसोपानम् तप्तकाञ्चनवेदिकम् मुष्णन्तमिव चक्षूंषि द्योतमानमिव श्रिया निर्मलम् प्रांशुभावत्वादुल्लिखन्तमिवाम्बरम् ततो मलिनसंवीताम् राक्षसीभिः समावृताम् उपवासकृशाम् दीनाम् निःश्वसन्तीम् पुनः पुनः ददर्श शुक्लपक्षादौ चन्द्ररेखामिवामला मन्दप्रख्यायमानेन रूपेण रुचिरप्रभा पिनद्धाम् धूमजालेन शिखामिव विभावसोः पीतेनैकेन संवीताम् क्लिष्टेनोत्तमवाससा सपङ्कामललङ्काराम् विपद्मामिव पद्मिनीम् पीडिताम् दुःखसन्तप्ताम् परिक्षीणाम् तपस्विनीम् ग्रहेणाङ्गारकेणेव पीडितामिव रोहिणीम् अश्रुपूर्णमुखीम् दीनाम् कृशामनशनेन च शोकध्यानपराम् दीनाम् नित्यम् दुःखपरायणाम् प्रियम् जनमपश्यन्तीम् पश्यन्तीम् राक्षसीगणम् स्वगणेन मृगीम् हीनाम् श्वगणेनावृतामिव नीलनागाभयावेण्या जघनम् गतयैकया नीलया नीरदापाये वनराज्यामहीमिव सुखार्हाम् दुःखसन्तप्ताम् व्यसनानामकोविदाम् ताम् विलोक्य विशालाक्षीमधिकम् मलिनाम् कृशाम् तर्कयामास सीतेति कारणैरुपपादिभिः ह्रियमाणा तदा तेन रक्षसा कामरूपिणा यथा रूपा हि दृष्टा सा तथा रूपेयमङ्गना पूर्णचन्द्राननाम् शुभ्रूम् चारुवृत्तपयोधरा कुर्वतीम् प्रभया देवीम् सर्वावितिमिरादिशः ताम् नीलकण्ठीम् बिम्बोष्ठीम् सुमध्याम् सुप्रतिष्ठिताम्। सीताम् पद्मपलाशाक्षीम् मन्मथस्य रतिम् यथा। इष्टाम् सर्वस्य जगतः पूर्णचन्द्रप्रभामिव। भूमौ सुतनुमासीनाम् नियतामिव तापसीम्। निःश्वासबहुलाम् भीरुम् भुजगेन्द्रवधूमिव। शोकजालेन महता विततेन न राजतीम्। संसक्ताम् धूमजालेन शिखामिव विभावसोः। ताम् स्मृतिमिव सन्दिग्धामृद्धिम् निपतितामिव। विहतामिव च श्रद्धामाशाम् प्रतिहतामिव। सोपसर्गाम् यथा सिद्धिम् बुद्धिम् सकलुषामिव। अभूतेनापवादेन कीर्तिम् निपतितामिव। रामोपरोधव्यथिताम् रक्षो गणनिपीडिताम्। अबलाम् मृगशावाक्षीम् वीक्षमाणाम् ततस्ततः। बाष्पाम्बुपरिपूर्णेन कृष्णवक्राक्षिपक्ष्मणा। वदनेनाप्रसन्नेन निःश्वसन्तीम् पुनः पुनः। मलपङ्कधराम् दीनाम् मण्डनार्हाममण्डिता। प्रभाम् नक्षत्रराजस्य कालमेघैरिवावृता। तस्य सन्दिदिहे बुद्धिस्तथा सीताम् निरीक्ष्य च। आम्नाया नाम योगेन विद्याम् प्रशिथिलामिव। दुःखेन बुबुधे सीताम् हनुमाननलङ्कृता। संस्कारेण यथा हीनाम् वाचमर्थान्तरम् गता। ताम् समीक्ष्य विशालाक्षीम् राजपुत्रीमनिन्दिता। तर्कयामास सीतेति कारणैरुपपादयन्। वैदेह्यायानि चाङ्गेषु तदा रामोऽन्वकीर्तयत्। तान्याभरणजालानि गात्रशोभीन्यलक्षयत्। सुकृतौ कर्णवेष्टौ च श्वदंष्ट्रौ च सुसंस्थितौ। मणिविद्रुमचित्राणि हस्तेष्वाभरणानि च। श्यामानि चरयुक्तत्वात् तथा संस्थानवन्ति च। तान्येवैतानि मन्येऽहम् यानि रामोऽन्वकीर्तयत्। तत्र यान्यवहीनानि तान्यहम् नोपलक्षये। यान्यस्यानावहीनानि तानीमानि न संशयः। पीतम् कनकपट्टाभम् स्रस्तम् तद्वसनम् शुभम्। उत्तरीयम् नगासक्तम् तदा दृष्टम् प्लवङ्गमैः। भूषणानि च मुख्यानि दृष्टानि धरणीतले। अनयैवापविद्धानि स्वनवन्ति महान्ति च। इदम् चिरगृहीतत्वाद्वसनम् क्लिष्टवत्तरम्। तथाप्यनूनम् तद्वर्णम् तथा श्रीमद्यथेतरत्। इयम् कनकवर्णाङ्गी रामस्य महिषी प्रिया। प्रणष्टापि सती यस्य मनसो न प्रणश्यति। इयम् सा यत्कृते रामश्चतुर्भिरिह तप्यते। कारुण्येनानुशंस्येन शोकेन मदनेन च। स्त्री प्रणष्टेति कारुण्यादाश्रितेत्यानृशंस्यतः। पत्नी नष्टेति शोकेन प्रियेति मदनेन च। अस्या देव्या यथा रूपमङ्गप्रत्यङ्गसौष्ठवम्। रामस्य च यथा रूपम् तस्येयमसि ते क्षणा। अस्या देव्या मनस्तस्मिंस्तस्य चास्याम् प्रतिष्ठितम्। तेनेयम् स च धर्मात्मा मुहूर्तमपि जीवति। दुष्करम् कृतवान् रामो हीनो यदनया प्रभुः। धारयत्यात्मनो देहम् न शोकेनावसीदति। एवम् सीताम् तथा दृष्ट्वा हृष्टः पवनसम्भवः। जगाम मनसा रामम् प्रशंस च तम् प्रभुम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 15 सर्गः।